wish you all happy 75th Republic Day. Take a commitment to do Surya Namaskar daily and keep your body and mind healthy. Now, this is the time to show your josh and love for India. Start your fitness journey with this fantastic initiative today. Bharat Mata Ki Jai! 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 धेयः सदा सवितृमण्डलमध्यवर्ती नारायण सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुर्धृतशङ्खचक्रः ॐ मित्राय नमः रवये नमः सूर्याय नमः भानवे नमः खगाय नमः पूष्णे नमः हिरण्यगर्भाय नमः मरिचये नमः ॐ
ॐ आदित्याय नमः। सवित्रे नमः। अर्काय नमः। भास्कराय नमः। श्री सवितृ सूर्य नारायणाय नमः। आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने, आयुः प्रज्ञा बलं वीर्यं तेजस्तेषां च जायते।